इंक्रीमेंट एंड डिक्रीमेंट ऑपरेटर्स इन C and C++ इति विषयकस्य स्पोकन ट्यूटोरियल प्रति स्वागतम्। अस्मिन् पाठे वयमिमान् विषयान् ज्ञास्यामः। इंक्रीमेंट तथा डिक्रीमेंट ऑपरेटर्स प्लस प्लस तद्यथा a++ इतीदमेकं पोस्ट फिक्स इंक्रीमेंट ऑपरेटर अस्ति। ++ a इतीदमेकं प्रीफिक्स इंक्रीमेंट ऑपरेटर अस्ति। माइनस तद्यथा a इतीदमेकं पोस्ट फिक्स डिक्रीमेंट ऑपरेटर अस्ति। -a इतीदमेकं प्रीफिक्स डिक्रीमेंट ऑपरेटर अस्ति। वयं टाइपकास्टिंग विषयमपि ज्ञास्यामः। पाठस्यास्य ध्वन्यङ्कनायाहम् उबुन्तु 11.10 ऑपरेटिंग सिस्टम तथा उबुन्तु मध्ये GCC तथा G++ कंपाइलर इत्यस्य 4.6.1 तमा आवृत्तिः एतेषाम् उपयोगं करोमि। ++ ऑपरेटर इतीदं विद्यमानं मूल्यम् एकेन वृद्धिं कारयति। a++ तथा ++ a इतीमे a = a+1 इत्यस्य समाने स्तः। माइनस ऑपरेटर इतीदं विद्यमानं मूल्यम् एकेन न्यूनं करोति। a तथा a इतीमे a = a-1 इत्यस्य समाने स्तः। अहमधुना C प्रोग्राम इत्यस्य साहाय्येन इंक्रीमेंट तथा डिक्रीमेंट ऑपरेटर्स प्रदर्शयामि। अहं प्रोग्राम रचितवान् अस्मि। अधुना कोड विवृणोमि। वयमत्र C मध्ये इंक्रीमेंट तथा डिक्रीमेंट ऑपरेटर इत्येताभ्यां कोड प्राप्तवन्तः। अत्र अहं a नाम्नः एकं इंटिजर वेरिएबल प्राप्तवान् अस्मि यस्य मूल्यं 1 वर्तते। एवं वयं a इत्यस्य मौल्ये परिवर्तनानि द्रष्टुं शक्नुमः। इदमस्माकमेवं ऑपरेटर्स इत्येतेषां कार्यविधानविषये अधिकतरज्ञानं यच्छति। अधुना पोस्टफिक्स इंक्रीमेंट ऑपरेटर कथं कार्यं करोतीति पश्यामः। अस्य प्रिंटफ स्टेटमेंट इत्यस्य फलितं 1 वर्तते। मूल्यं न परिवर्त्यते यतोहि पोस्टफिक्स ऑपरेशन इतीदं ऑपरेंड इत्यस्य परीक्षणादनन्तरम् एव सम्भवति। यदि एकं क्रिया a++ उपरि कार्यं करोति तर्हि इदं a इत्यस्य अद्यतनमौल्यस्योपरि कार्यं करोति। पश्चादिदं a इत्यस्य मूल्यं वृद्धिं याति। अधुना वयमत्र a इत्यस्य मूल्यं पश्यामः। इदं 1 इत्यनेन वृद्धिं गतः। वयं पुनः a इतीदं 1 इत्यस्मै इनिशियलाइज कुर्मः येन परिवर्तनानि प्रतिबिम्बयति। वयमधुना प्रीफिक्स इंक्रीमेंट ऑपरेटर प्रति आगच्छामः। इदं प्रिंटफ स्टेटमेंट 2 इति मूल्यं मुद्रापयति। यतोहि एकं प्रीफिक्स ऑपरेशन इतीदं ऑपरेंड इत्यस्य परीक्षणात् प्रागेव सम्भवति। अतः a इत्यस्य मूल्यं एकेन वृद्धिं याति ततः मुद्राप्यते च। वयं पुनः a इत्यस्य मूल्यं मुद्रापयामः येन पुनः परिवर्तनानि न भवेयुरिति द्रष्टुं शक्नुमः। अधुना एक्सिक्यूट कृत्वा कोड परीक्षामहे। अहम् अधस्तनपङ्क्ति कमेंट करोमि। टङ्कयन्तु /*/ सेव् नुदन्तु। अहं मम सञ्चिकां incrdecr.c इति रक्षितवान्। Ctrl Alt तथा T कीलकानि युगपन् नुत्वा टर्मिनल उद्घाटयन्तु। कंपाइल कर्तुं टर्मिनल मध्ये GCC स्पेस् incrdecr.c स्पेस् -o स्पेस् incr इति टङ्कयित्वा enter नुदन्तु। एक्सिक्यूट कर्तुं /incr इति टङ्कयित्वा enter नुदन्तु। स्क्रीन उपरि औट्पुट दर्शितम्। इदम् औट्पुट भवद्भिः a++ मुद्रापितेन आगतम्। इदम् औट्पुट भवद्भिः ++ a मुद्रापितेन आगतम्। पश्यामः यत् पूर्वचर्चितप्रकारेणैव फलितम् आगतम्। अधुना अवशिष्ट प्रोग्राम प्रति आगच्छामः। अधुना अहं पोस्टफिक्स तथा प्रीफिक्स डिक्रीमेंट ऑपरेटर्स विवृणोमि। अत्रत्यं च मल्टीलाइन कमेंट्स निष्कासयन्तु। अधुना पुनः a इत्यस्मै 1 इति मूल्यम् असाइन कुर्वन्तु। पूर्वोक्तरीत्या इदं प्रिंटफ स्टेटमेंट 1 इति मूल्यम् आउटपुट करोति। a इत्यस्य मूल्यं यदा a इतीदं परीक्ष्यते तदा न्यूनं भविष्यति यतः इदं पोस्टफिक्स एक्सप्रेशन वर्तते। अग्रिमं स्टेटमेंट a इत्यस्य मूल्यं 0 इति मुद्राप्यते। a इत्यस्य मूल्यं एकेन अपचयं याति। वयमधुना प्रीफिक्स डिक्रीमेंट ऑपरेटर प्राप्तवन्तः।
प्रिंटफ स्टेटमेंट इत्यस्य आउटपुट 0 भविष्यति यतोहि इदं प्रीफिक्स ऑपरेशन वर्तते ऑपरेंड इत्यस्य परीक्षणात् प्रागेव प्रीफिक्स ऑपरेशन संजायते इदं प्रिंटफ स्टेटमेंट 0 इति आउटपुट यच्छति a इत्यस्य मूल्ये पुनः परिवर्तनं न क्रियते रिटर्न 0 इति टङ्कयित्वा समाप्तेः कर्ली ब्रैकेट स्थापयन्तु सेव नुदन्तु टर्मिनल प्रति आगच्छन्तु कंपाइल कर्तुं टर्मिनल मध्ये जीसीसी स्पेस incrdecr.c स्पेस -o स्पेस incr इति टङ्कयित्वा एंटर नुदन्तु एक्जिक्यूट कर्तुं ./incr इति टङ्कयित्वा एंटर नुदन्तु इदं आउटपुट वर्तते यदा भवद्भिः a इतीदं मुद्राप्यते इदं आउटपुट वर्तते भवद्भिः यदा भवद्भिः a इतीदं मुद्राप्यते अतः अधुना वयं इंक्रीमेंट तथा डिक्रीमेंट ऑपरेटर अनयोः कार्यविधानं पश्यामः यदि वयं इदमेव प्रोग्राम C++ मध्ये कर्तुम् इच्छामः तर्हि C कोड मध्ये कानिचन परिवर्तनानि अस्माभिः करणीयानि भवन्ति अहम् एडिटर प्रति आगच्छामि अत्र C++ फाइल आवश्यकेन कोड इत्यनेन सह वर्तते अवलोक्यतां यत् हेडर इतीदं C फाइल तः भिन्नं वर्तते वयं यूजिंग नेमस्पेस स्टेटमेंट अपि प्राप्तवन्तः पुनः पश्यन्तु यत् आउटपुट स्टेटमेंट अपि C++ मध्ये काउट वर्तते इमौ भेदौ हित्वा अन्यत्र कोड्स् समानान्येव सन्ति फाइल इतीदं सेव कुर्वन्तु तत्तु .cpp एक्सटेंशन द्वारा जातम् अधुना कोड इतीदं कंपाइल कुर्मः टर्मिनल उद्घाट्य g++ स्पेस incrdecr.cpp स्पेस -o स्पेस incr इति टङ्कयित्वा एंटर नुदन्तु एक्जिक्यूट कर्तुं ./incr टङ्कयित्वा एंटर नुदन्तु स्क्रीन उपरि आउटपुट प्रदर्शितम् अतः वयं पश्यामः यत् आउटपुट इतीदं C प्रोग्राम इवैव अस्ति वयं टाइपकास्टिंग कल्पनां प्राप्तवन्तः C तथा C++ उभयोः मध्येपि इदं समानं मार्गं इम्प्लिमेंट कर्तुमनुसरति एकप्रकारकस्य वेरिएबल इतीदं अन्यस्मै परिवर्तयितुं टाइपकास्टिंग उपयुज्यते पेरेन्थिसिस् मध्ये भवदभीष्टं डेटा टाइप आवेष्टनेन टाइपकास्टिंग इतीदं क्रियते इदं कास्ट इतीदं भवद्भिः कास्ट क्रियमाणस्य वेरिएबल इत्यस्य पुरतः स्थापितम् इदं टाइपकास्ट इतीदं केवलम् एकस्यै क्रियायै मान्यं वर्तते अधुना a इतीदं एकक्रियायै फ्लोट वेरिएबल भूत्वा व्यवहरति मया रचितम् एकम् उदाहरणम् अत्र अस्ति अहमधुना कोड विवृणोमि वयमादौ a तथा b इति द्वौ वेरिएबल्स् इंटिजर रूपेण तथा c इतीदं फ्लोट रूपेण डिक्लेयर कृतवन्तः a इत्यस्य मूल्यं 5 इत्यस्मै असाइन् जातं तथा b इत्यस्य मूल्यं 2 इत्यस्मै वयं a तथा b अनयोरुपरि क्रियां करिष्यामः वयं a इतीदं b इत्यनेन विभजाम फलितं c मध्ये स्थापयाम वयं %.2f इतीदं 2 दशमांशस्थानं द्योतयितुम् उपयुक्तवन्तः फलितं 2.00 इति प्रदर्श्यते परन्तु चिन्तितं 2.50 आसीत् फ्रैक्शनल विभागः a तथा b इति द्वेपि ऑपरेंड्स इंटिजर्स वर्तन्ते इत्यतः ट्रंकेटेड जातः अतः सम्यक् विभजनं कर्तुम् ऑपरेंड्स मध्ये एकं फ्लोट इत्यस्मै टाइपकास्ट भवेदेव वयमत्र a इतीदं फ्लोट इत्यस्मै टाइपकास्टिंग कुर्मः अतोऽधुना c इतीदं सम्यक् विभजनस्य मूल्यं धारयति अधुना सम्यक् विभजनस्य मूल्यं प्रदर्शितम् उत्तरं तु यथा अपेक्षितं तथा 2.50 वर्तते रिटर्न 0 सेमिकोलन इति टङ्कयित्वा समाप्तेः कर्ली ब्रैकेट उपयुज्य पिदधतु सेव नुदन्तु इदं फाइल .c एक्सटेंशन इत्यनेन सह रक्षन्तु अहं मम फाइल typecast.c इति सेव कृतवान् अस्मि टर्मिनल उद्घाटयन्तु कंपाइल कर्तुं gcc स्पेस typecast.c स्पेस -o स्पेस टाइप इति टङ्कयित्वा एंटर नुदन्तु एक्जिक्यूट कर्तुं ./type इति टङ्कयित्वा एंटर नुदन्तु आउटपुट प्रदर्शितं दृश्यते मूल्यद्वयस्य दर्शनेन वयं टाइपकास्टिंग इत्यस्य परिणामं पश्यामः अधुना पाठस्य सारं पश्यामः अस्मिन् पाठे वयम् इमान् विषयान् ज्ञातवन्तः इंक्रीमेंट तथा डिक्रीमेंट ऑपरेटर्स कथमुपयोक्तव्यमिति फॉर्म्स पोस्टफिक्स तथा प्रीफिक्स इत्येतेषां विषयम् अपि च टाइपकास्टिंग तथा तस्य विनियोगं च एकं पाठनियोजनम् अधस्तन एक्सप्रेशन इत्यस्मै परिहाराय एकं प्रोग्राम लिखन्तु a divided by b plus c divided by d a b
C तथा D इत्येतेषां मूल्यानि यूजर द्वारा इन्पुट रूपेण प्रापणीयम्। सम्यक् विभजनं कर्तुं टाइपकास्टिंग इत्यस्य उपयोगं कुर्वन्तु। अधस्तन लिंक मध्यस्थं वीडियो पश्यन्तु। इदं स्पोकेन ट्यूटोरियल प्रोजेक्ट इत्यस्य विवरणं यच्छति। उत्तमं बैंडविड्थ नास्ति चेत् डाउनलोड कृत्वा पश्यन्तु। स्पोकेन ट्यूटोरियल प्रोजेक्ट गणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालां चालयति। ऑनलाइन परीक्षायाम् उत्तीर्णेभ्यः प्रमाणपत्रं च यच्छति। अधिकविवरणार्थं contact@spoken-tutorial.org इत्यस्मै लिखन्तु। स्पोकेन ट्यूटोरियल प्रकल्पः टॉक टू ए टीचर प्रोजेक्ट इत्यस्य भागोऽस्ति। इदं राष्ट्रिय साक्षरता मिशन ICT MHRD भारतसर्वकारस्य अनुदानं प्राप्तवदस्ति। अधिकविवरणं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। पाठस्यास्य अनुवादकः प्रवाचकश्च श्रीनवीनभट्टः उप्पिनपट्टणम्। धन्यवादाः।